यतिराजसप्तति। कमप्याद्यं गुरुं वन्दे कमलाग्रहमेदिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं सह धर्मचरीं शौरेः समन्त्रितजगद्दिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहां यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं षट्ठारिं तमुपास्महे नातेन मुनिनाथेन भवेयं नातवानहं यस्य नैगम्यकं तत्त्वं हस्तामलकतां गतं प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकं प्रसादयति यः सूक्तिस्वाधीनप्रतिकां श्रुतिम् उपवीतिनमूर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तं शरणागतसातवाहमीडे शिखया शेखरणं पतियतीनां तातागतानां गलतिगमनिका कापिली क्वापिलीना चीनाकानादवाने द्रोहिण अरिगरः सौरभन्ना अरवन्ते श्यामा कौमारलोक्तिर्द्रोहिण अरिगरः गौरवादूरवान्तं काशङ्काशङ्कराजे भजति यतिपतौ भद्रवेदीं त्रिवेदीम् उपशमितकृदृष्टिविप्लवानाम् उपनिषदामुपचारदीपिकेयं कबलितभगवद्विभूतियुग्मां दिशतु मतिं यतिराजसप्ततिर्नः आशामतङ्गजगनानविषह्य वेगान् पादे यतिक्षितिभृतः प्रसभं निरुन्धन् कार्यः कथाः वकुतूहलिभिः परेषां कर्णे शेषकवितार्किकसिंहनादः।